Okay. Oh. ॐ शिवशक्त्या युक्तो। ॐ शिवशक्त्या युक्तो। यदि भवति शक्तः प्रभवितुम्। यदि भवति शक्तः प्रभवितुम्। न चेदेवं देवो। न चेदेवं देवो। न खलु कुशलः स्पन्दितुमपि। न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्याम्। अतस्त्वामाराध्याम्। हरिहरविरिञ्चादिभिरपि। हरिहरविरिञ्चादिभिरपि। प्रणन्तुं स्तोतुं वा। प्रणन्तुं स्तोतुं वा। कथमकृतपुण्यः प्रभवति। कथमकृतपुण्यः प्रभवति। कलाभ्यां। कलाभ्यां। चोडालङ्कृतशशिकलाभ्यां। चोडालङ्कृतशशिकलाभ्यां। निजतपः फलाभ्यां। निजतपः फलाभ्यां। भक्तेषु प्रकटितफलाभ्यां। भक्तेषु प्रकटितफलाभ्यां। भवतु मे शिवाभ्यां। भवतु मे शिवाभ्याम्। अस्तोकत्रिभुवनशिवाभ्यां। अस्तोकत्रिभुवनशिवाभ्यां। हृदि पुनर्भवाभ्यां। हृदि पुनर्भवाभ्याम्। आनन्दस्फुरदनुभवाभ्यां न तिर्यम्। आनन्दस्फुरदनुभवाभ्यां न तिर्यम्। गलन्ति शम्भो। गलन्ति शम्भो। त्वच्चरितसरितः। त्वच्चरितसरितः। किल्बिषरजो दलन्ति। किल्बिषरजो दलन्ति। धीकुल्यासरणिषु पतन्ति। धीकुल्यासरणिषु पतन्ति। विजयतां दिशन्ति। विजयतां दिशन्ति। संसारभ्रमण। संसारभ्रमण। परितापोपशमनं वसन्ति। परितापोपशमनं वसन्ति। मच्चेतो ह्रदभुवि। मच्चेतो ह्रदभुवि। शिवानन्दलहरी। शिवानन्दलहरी। त्रयीवेद्यं हृद्यं। त्रयीवेद्यं हृद्यं। त्रिपुरहरमाद्यं त्रिनयनं। त्रिपुरहरमाद्यं त्रिनयनं। जटाभारोदारं। जटाभारोदारं। चलदुरगहारं मृगधरं। चलदुरगहारं मृगधरं। महादेवं देवं। महादेवं देवं। मयि सदय भावं पशुपतिं। मयि सदय भावं पशुपतिं। चिदालम्बं साम्बं। चिदालम्बं शाम्बं। शिवमतिविडम्बं हृदि भजे। शिवमतिविडम्बं हृदि भजे। सहस्रं वर्तन्ते। सहस्रं वर्तन्ते। जगति विबुधा क्षुद्रफलदा। जगति विबुधा क्षुद्रफलदा। न मन्ये स्वप्ने वा। न मन्ये स्वप्ने वा। तदनुसरणं तत्कृतफलम्। तदनुसरणं तत्कृतफलम्। हरिब्रह्मादीनामपि। हरिब्रह्मादीनामपि। निकटभाजामसुलभम्। निकटभाजामसुलभम्। चिरं याचे शम्भो। चिरं याचे शम्भो। शिव तव पदाम्भोज भजनम्। शिव तव पदाम्भोज भजनम्। स्मृतौ शास्त्रे वैद्ये। स्मृतौ शास्त्रे वैद्ये। शकुन कविता गानफणितौ। शकिन कविता गानफणितौ। पुराणे मन्त्रे वा। पुराणे मन्त्रे वा। स्तुतिनटनहास्येष्वचतुरः। स्तुतिनटनहास्येष्वचतुरः। कथं राज्ञां प्रीतिर्भवति। कथं राज्ञां प्रीतिर्भवति। मयि कोऽहं पशुपते। मयि कोऽहं पशुपते। पशुं मां सर्वज्ञ। पशुं मां सर्वज्ञ। प्रथितकृपया पालय विभो। प्रथितकृपया पालय विभो। घटो वा मृत्पिण्डोऽपि। घटो वा मृत्पिण्डोऽपि। अनुरपि च धूमोऽग्निरचलः। अनुरपि च धूमोऽग्निरचलः। पटो वा तन्तुर्वा। पटो वा तन्तुर्वा। परिहरति किं घोरशमनम्। परिहरति किं घोरशमनम्। वृथा कण्ठक्षोभं वहसि। वृथा कण्ठक्षोभं वहसि। तरसा तर्कवचसा। तरसा तर्कवचसा। पदाम्भोजं शम्भो। पदाम्भोजं शम्भो। भज परमसौख्यं व्रजसुधीः। भज परमसौख्यं व्रजसुधीः। मनस्ते पादाब्जे निवसतु। मनस्ते पादाब्जे निवसतु। वचस्तोत्रफणितौ। वचस्तोत्रफणितौ। करौ चाभ्यर्चायां। करौ चाभ्यर्चायां। श्रुतिरपि कथाकर्णनविधौ। श्रुतिरपि कथाकर्णनविधौ। तव ध्याने बुद्धिः। तव ध्याने बुद्धिः। नयनयुगलं मूर्तिविभवे। नयनयुगलं मूर्तिविभवे। परग्रन्थान् कैर्वा। परग्रन्थान् कैर्वा। परमशिव जाने परमतः। परमशिव जाने परमतः। यथा बुद्धिः शुक्तौ। यथा बुद्धिः शुक्तौ। रजतमिति चाकाश्मनि काचास्मनि मणिः। रजतमिति काचास्मनि मणिः। जले पैष्ठे क्षीरं भवति। जले पैष्ठे क्षीरं भवति। मृगतृष्णासु सलिलम्। मृगतृष्णासु सलिलम्। तथा देवभ्रान्त्या भजति। तथा देवभ्रान्त्या भजति। भवदन्यं जडजनो। भवदन्यं जडजनो। महादेवेशं त्वां। महादेवेशं त्वां। मनसि च नमत्वा पशुपते। मनसि च नमत्वा पशुपते। गभीरे कासारे। गभीरे कासारे। विशति विजने घोरविपिने। विशति विजने घोरविपिने। विशाले शैले च। विशाले शैले च। भ्रमति कुसुमार्थं जडमतिः। भ्रमति कुसुमार्थं जडमतिः। समर्प्यैकं चेतः। समर्प्यैकं चेतः। सरसिजमुमानाथ भवते। सरसिजमुमानाथ भवते। सुखेनावस्थातुं। सुखेनावस्थातुं। जन इह न जानाति किमहो। जन इह न जानाति किमहो। नरत्वं देवत्वं। नरत्वं देवत्वं। नगवनमृगत्वं अशकता। नगवनमृगत्वं अशकता। पशुत्वं कीटत्वं। पशुत्वं कीटत्वं। भवतु विहगत्वादिजननं। भवतु विहगत्वादिजननं। सदा त्वत्पादाब्जस्मरण। सदा त्वत्पादाब्जस्मरण। परमानन्दलहरी। परमानन्दलहरी। विहारासक्तं चेत्। विहारासक्तं चेत्। हृदयमिह किं तेन वपुषा। हृदयमिह किं तेन वपुषा। वटुर्वा गेही वा। वटुर्वा गेही वा। यतिरपि जटी वा तदितरो। यतिरपि जटी वा तदितरो। नरो वा यः कश्चिद् भवतु। नरो वा यः कश्चिद् भवतु। भव किं तेन भवति। भव किं तेन भवति। यदीयं हृत्पद्मं। यदीयं हृत्पद्मं। यदि भवदधीनं पशुपते। यदि भवदधीनं पशुपते। तदीयस्त्वं शम्भो। तदीयस्त्वं शम्भो। भवसि भवभारं च वहसि। भवसि भवभारं च वहसि। गुहायां गेहे वा। गुहायां गेहे वा। बहिरपि वने वाद्रिशिखरे। बहिरपि वने वाद्रिशिखरे। जले वा वह्नौ वा। जले वा वह्नौ वा। वसतु वसतेः किं वद फलम्। वसतु वसतेः किं वद फलम्। सदा यस्यैवान्तःकरणमपि। सदा यस्यैवान्तःकरणमपि। शम्भो तव पदे। शम्भो तव पदे। स्थितं चेद्योगोऽसौ। स्थितं चेद्योगोऽसौ। स च परमयोगी स च सुखी। स च परमयोगी स च सुखी। असारे संसारे। असारे संसारे। निज भजन दूरे जडधिया। निज भजन दूरे जडधिया। भ्रमन्तं मामन्धं। भ्रमन्तं मामन्धं। परमकृपया पातुमुचितं। परमकृपया पातुमुचितं। मदन्यः को दीनः। मदन्यः को दीनः। तव कृपण रक्षाति निपुणः। तव कृपण रक्षाति निपुणः। त्वदन्यः को वा मे। त्वदन्यः को वा मे। त्रिजगति शरण्यः पशुपते। त्रिजगति शरण्यः पशुपते। प्रभुस्त्वं दीनानां खलु। प्रभुस्त्वं दीनानां खलु। परमबन्धुः पशुपते। परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि। प्रमुख्योऽहं तेषामपि। किमुत बन्धुत्वमनयोः। किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः। त्वयैव क्षन्तव्याः। शिवमदपराधाश्च सकलाः। शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यं। प्रयत्नात् कर्तव्यं। मदवनमियं बन्धुसरणिः। मधुवनमियं बन्धुसरणिः। उपेक्षा नो चेत् किम्। उपेक्षा नो चेत् किम्। न हरसि भवध्यानविमुखाम्। न हरसि भवध्यानविमुखाम्। दुराशा भूयिष्ठाम्। दुराशा भूयिष्ठाम्। विधिलिपिमशक्तो यदि भवान्। विधिलिपिमशक्तो यदि भवान्। शिरस्तद्वैधात्रम्। शिरस्तद्वैतात्रम्। न न खलु सुवृत्तं पशुपते। न न खलु सुवृत्तं पशुपते। कथं वा निर्यत्नं। कथं वा निर्यत्नं। करनखमुखेनैव लुलितं। करनखमुखेनैव लुलितं। विरिञ्चि दीर्घायुर्भवतु। विरिञ्चिर्दीर्घायुर्भवतु। भवता तत्परशिरः। भवता तत्परशिरः। चतुष्कं संरक्ष्यं। चतुष्कं संरक्ष्यं। स खलु भुवि दैन्यं लिखितवान्। स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां। विचारः को वा मां। विशद कृपया पाति शिवते। विशद कृपया पाति शिवते। कटाक्षव्यापारः। कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। स्वयमपि च दीनावनपरः। फलाद्वा पुण्यानां। फलद्वा पुण्यानां। मयि करुणया वा त्वयि विभो। मयि करुणया वा त्वयि विभो। प्रसन्नेऽपि स्वामिन्। प्रसन्नेऽपि स्वामिन्। भवदमलपादाब्जयुगलम्। भवदमलपादाब्जयुगलम्। कथं पश्येयम्। कथं पश्येयम्। मां स्थगयति। मां स्थगयति। नमः सम्भ्रमजुषाम्। नमः सम्भ्रमजुषाम्। निलिम्पानां श्रेणिः। निलिम्पानां श्रेणिः। निजकनकमाणिक्यमकुटैः। निजकनकमाणिक्यमकुटैः। त्वमेको लोकानां। त्वमेको लोकानां परमफलदो दिव्यपदवी परमफलदो दिव्यपदवीम् वहन्तस्त्वन्मूलां वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः। पुनरपि भजन्ते हरिमुखाः। कियद्वा दाक्षिण्यं तव शिव कियद्वा दाक्षिण्यं तव शिव मदाशा च कियती मदाशा च कियती कदा वा मद्रक्षां कदा वा मद्रक्षां वहसि करुणापूरितदृशा वहसि करुणापूरितदृशा दुराशा भूयिष्ठे दुराशा भूयिष्ठे दुरधिपगृहद्वारघटके दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरन्ते संसारे दुरितनिलये दुःखजनके दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि मदायासं किं नव्यनपि नयपि व्यपनयसि न व्यपनयसि कस्योपकृतये कस्योपकृतये। वदेयं प्रीतिश्चेत् वदेयं प्रीतश्चेत् शिवकृतार्थाः खलु वयम् तव शिवकृतार्था खलु वयम् तव शिवकृतार्थाः खलु वयम् तव शिवकृतार्था खलु वयम् सदा मोहाटव्यां सदा मोहाटव्याम् चरति युवतीनां कुचगिरौ चरति युवतीनां कुचगिरौ नटत्याशाशाखासु नटथ्याशाशाकाशु अटति झटिति स्वैरमभितः अटति झटिति स्वैरमभितः कपालिन् भिक्षो मे कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलम् हृदयकपिमत्यन्तचपलम् दृढं भक्त्या बुद्ध्वा बद्ध्वा दृढं भक्त्वा बद्ध्वा शिवभवदधीनं कुरु विभो। शिवभवदधीनं कुरु विभो। धृतिस्तम्भाधारां धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां प्रतिदिवससन्मार्गघटितां स्मरारे स्मरारे मच्चेतस्फुटपटकुटीं मच्चेतस्फुटपटकुटीं प्राप्य विशदां प्राप्य विशदां जयस्वामिन् शक्त्या सह जयस्वामिन् शक्त्या सह शिवगणैः सेवित विभो शिवगणैः सेवित विभो। प्रलोभाद्वैरार्ताहरण प्रलोभाद्यैरत्ताहरण परतन्त्रो धनिगृहे परतन्त्रो धनिगृहे प्रवेशोद्युक्तः सन् प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते भ्रमति बहुधा तस्करपते इमं चेतश्चोरं इमं चेतश्चोरं कथमिह सहे शङ्कर विभो कथमिह सहे शङ्कर विभो। तवाधीनं कृत्वा तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां मयि निरपराधे कुरु कृपां करोमि त्वत्पूजां करोमि त्वत्पूजां सपदि सुखदो मे भव विभो सपदि सुखदो मे भव विभो। विधित्वं विष्णुत्वं विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगता दिवि भुवि वहन् पक्षिमृगथा अदृष्ट्वा तत्खेदम् अदृष्ट्वा तत्खेदम्। कथमिह सहे शङ्कर विभो। कथमिह सहे शङ्कर विभो। कदा वा कैलासे। कदा वा कैलासे। कनकमणिसौधे सह गणैः। कनकमणिसौधे सह गणैः। वसन् शम्भोरग्रे। वसन् शम्भोरग्रे। स्फुटघटितमूर्धाञ्जलिपुटः। स्फुटघटितमूर्धाञ्जलिपुटः। विभो साम्भ स्वामिन्। विभो साम्ब स्वामिन्। परमशिव पाहीति निगदन्। परमशिव पाहीति निगदन्। विधातॄणां कल्पान्। विधातॄणां कल्पान्। क्षणमिव विनेष्यामि सुखतः। क्षणमिव विनेष्यामि सुखतः। स्तवैर्ब्रह्मादीनां। तवैर्ब्रह्मादीनां। जय जय वचोभिर्नियमिनां। जय जय वचोभिर्नियमिनां। गणानां केलीभिः। गणानां केलीभिः। मदकलमहोक्षस्य ककुदी। मदकलमहोक्षस्य ककुदी। स्थितं नीलग्रीवं। स्थितं नीलग्रीवं। त्रिनयनमुमाश्लिष्टवपुषम्। त्रिनयनमुमाश्लिष्टवपुषम्। कदा त्वां पश्येयं। कदा त्वां पश्येयं। करधृतमृगं खण्डपरुषुं परशुं। करधृतमृगं खण्डपरुषम्। कदा वा त्वां दृष्ट्वा। कदा वा त्वां दृष्ट्वा। गिरिश तव भव्याङ्घ्रियुगलं। गिरिश तव भव्याङ्घ्रियुगलं। गृहीत्वा हस्ताभ्यां। गृहीत्वा हस्ताभ्यां। शिरसि नयने वक्षसि वहन्। शिरसि नयने वक्षसि वहन्। समाश्लिष्याघ्राय। समाश्लिष्याघ्राय। स्फुटजलजगन्धान् परिमलान्। स्फुटजलजगन्धान् परिमलान्। अलभ्यां। अलभ्यां। ब्रह्माद्यैर्मुदमनुभविष्यामि हृदये। ब्रह्मैद्यरमुदमनुष्या मनुभविष्यामि हृदये। ब्रह्माद्यैः। ब्रह्माद्यैः। मुदमनुभविष्यामि। मुदमनुभविष्यामि। हृदये। हृदये। करस्थे हेमाद्रौ। करस्थे हेमाद्रौ। गिरिशनिकटस्थे धनपतौ। गिरिशनिकटस्थे धनपतौ। गृहस्थे स्वर्भुजां। गृहस्थे स्वर्भुजाम्। अमरसुरभिचिन्तामणिगणे। अमरसुरभिचिन्तामणिगणे। शिरस्थे शीतांशौ। शिरस्ते सीतांसौ। चरणयुगलस्थेऽखिलशुभे। चरणयुगलस्थे किल शुभे। कमर्थं दास्येऽहं। कमर्थं दास्येऽहं। भवतु भवदर्थं मम मनः। भवतु भवदर्थं मम मनः। सारूप्यं तव पूजने। सारूप्यं तव पूजने। शिवमहादेवेति सङ्कीर्तने। शिवमहादेवेति सङ्कीर्तने। सामीप्यं शिवभक्तिधुर्यजनता। सामीप्यं शिवभक्तिधुर्यजनता। साङ्गत्य सम्भाषणे। साङ्गत्य सम्भाषणे। सालोक्यं च चराचरात्मकतनुध्याने। सालोक्यं च चरचरात्मकनुध्याने। सालोक्यं च। सालोक्यं च। चराचरात्मक। चराचरात्मक। तनुध्याने भवानीपते। तनुध्याने भवानीपते। सायुज्यं मम सिद्धिमत्र भवति। सायुज्यं मम सिद्धमत्र भवति। स्वामिन् कृतार्थोऽस्म्यहम्। स्वामिन् कृतार्थोऽस्म्यहम्। त्वत्पादाम्बुजमर्चयामि। त्वत्पादाम्बुजमर्चयामि। परमं परमं त्वां चिन्तयाम्यन्वहम्। त्वां चिन्तयाम्यन्वहम्। त्वामीशं शरणं व्रजामि। त्वामीशं शरणं व्रजामि। वचसा त्वामेव याचे प्रभो। वचसा त्वामेव याचे विभो। वीक्षां मे दिश चाक्षुषीम्। वीक्षा मे दिश चाक्षुषीम्। सकरुणां सकरुणां दिव्यैश्चिरं प्रार्थितां। दिव्यैश्चिरं प्रार्थितां। शम्भो लोकगुरो। शम्भो लोकगुरो। मदीयमनसः। मदीयमनसः। सौख्योपदेशं कुरु। सौख्योपदेशं कुरु। वस्त्रोद्धूतविधौ। वस्त्रोद्धूतविधौ। सहस्रकरता। सहस्रकरता। पुष्पार्चने विष्णुता। पुष्पार्चने विष्णुता। गन्धे गन्धवहात्मतान्नपचने। गन्धे गन्धवहात्मतान् वचने पचने। बर्हिर्मुखाध्यक्षता। बर्हिर्मुखाध्यक्षता। पात्रे काञ्चन गर्भतास्ति मयि चेत्। पात्रे काञ्चन गर्भतास्ति मयि चेत्। बालेन्दुचूडामणे। बालेन्दुचूडामणे। शुश्रूषां करवाणि ते पशुपते। शुश्रूषां करवाणि ते पशुपते। स्वामिन् त्रिलोकी गुरु। स्वामिन् त्रिलोकी गुरो। नालं वा परमोपकारकमिदं। नालं वा परमोपकारकमिदम्। एकं पशूनां पते। त्वेकं पशूनां पते। पश्यन् कुक्षिगतान्। पश्यन् कुक्षिगतान्। चराचरगणान्। चराचरगणान्। बाह्यस्थितान् रक्षितुम्। बाह्यस्थितान् रक्षितुम्। सर्वामर्त्यपलायनौषधम्। सर्वामत्यपलायनौषधम्। अतिज्वालाकरं भीकरम्। अतिज्वालाकरं भीकरम्। निक्षिप्तं गरलं। निक्षिप्तं गरलं। गलेन गिलितं। गलेन गिलितं। नोद्गीर्णमेव त्वया। नोद्गीर्णमेव त्वया। ज्वालोग्रः सकलामरातिभयदः। ज्वालोग्रः सकलामरातिभयदः। क्ष्वेलः कथं वा त्वया। क्ष्वेलः कथं वा त्वया। दृष्टः किञ्च खरे द्रुतः। दृष्टः किं च करे धृतः। करतले किं पक्वजम्बूफलम्। करतले किं पक्वजम्बूफलम्। जिह्वायां निहितश्च। जिह्वायां निहितश्च। सिद्धगुटिका वा। सिद्धगुटिका वा। कण्ठदेशे भृतः। कण्ठदेशे भृतः। किं ते नीलमणिर्विभूषणमयम्। किं ते नीलमणिर्विभूषणमयम्। शम्भो महात्मन् वद। शम्भो महात्मन् वद। नालं वा सकृदेव। नालं वा सकृदेव। देव भवतः सेवानतिर्वानुतिः। देव भवतः सेवानतिर्वानुतिः। पूजा वा स्मरणं। पूजा वा स्मरणं। कथा श्रवणमप्यालोकनं मादृशाम्। कथाश्रवणमप्यालोकनं मादृशाम्। स्वामिन्न स्थिरदेवतानुसरणायासेन। स्वामिन्न स्थिरदेवतानुसरणान् शरणायसेन। शरणायासेन। शरणायासेन। किं लभ्यते। किं लभ्यते। का वा मुक्तिरितः कुतो भवति चेत्। का वा मुक्तिरितः कुतो भवति चेत्। किं प्रार्थनीयं तथा। किं प्रार्थनीयं तथा। किं ब्रूमस्तव साहसं पशुपते। किं ब्रूमस्तव साहसं पशुपते। कस्यास्ति शम्भो भवद्धैर्यं। कस्यास्ति शम्भो भवद्धैर्यं। चेदृशमात्मनस्थितिरियं। चेदृशमात्मनस्थितिरियं। चान्यैः कथं लभ्यते। चान्यैः कथं लभ्यते। भ्रश्यद्देव गणं। भ्रश्यद्देवगणं। त्रसन्मुनिगणं। त्रसन्मुनिगणं। नश्यत्प्रपञ्चं लयं। नश्यत्प्रपञ्चं लयम्। पश्यन्निर्भय एक एव। पश्यन्निर्भय एक एव। विहरत्यानन्दसान्द्रो भवान्। विहरत्यानन्दसान्द्रो भवान्। योगक्षेमधुरन्धरस्य। योगक्षेमधुरन्धरस्य। सकलश्रेयः प्रदोद्योगिनो। सकलश्रेयःप्रदोद्योगिनो। दृष्टादृष्टमतोपदेशकृतिनो। दृष्टादृष्टमतोपदेशकृतिनो। बाह्यान्तरव्यापिनः। बाह्यान्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः। सर्वज्ञस्य दयाकरस्य भवतः। किं वेदितव्यं मया। किं वेदितव्यं मया। शम्भो। शम्भो। त्वं परमान्तरङ्ग इति मे। त्वं परमान्तरङ्ग इति मे। चित्ते स्मराम्यन्वहम्। चित्ते स्मराम्यन्वहम्। भक्तो भक्तिगुणावृते। भक्तो भक्तिगुणावृते। मुदमृतापूर्णे प्रसन्ने मनः। मुदमृता पूर्णे प्रसन्ने मनः। कुम्भे साम्भ। कुम्भे साम्ब। तवाङ्घ्रिपल्लवयुगम्। तवाङ्घ्रिपल्लवयुगम्। संस्थाप्य संवित्फलम्। संस्थाप्य संवित्फलम्। सत्त्वं मन्त्रमुदीरयन्। सत्त्वं मन्त्रमुदीरयन्। निजशरीरागारशुद्धिं वहन्। निजशरीरागारशुद्धिं वहन्। पुण्याहं प्रकटीकरोमि रुचिरम्। पुण्याहं प्रकटीकरोमि रुचिकरं रुचिरं। कल्याणमापादयन्। कल्याणमापादयन्। आम्नायाम्बुधिमादरेण। आम्नायाम्बुधिमादरेण। सुमनः सङ्घासमुद्यन्मनो। सुमनः समुद्यन्मनो। मन्धानं दृढभक्तिरज्जुसहितं। मन्थानं दृढभक्तिरज्जुसहितं। कृत्वा मथित्वा ततः। कृत्वा मथित्वा ततः। सोमं कल्पतरुं। सोमं कल्पतरुं। सुपर्वसुरभिं। सुपर्वसुरभिं। चिन्तामणिं धीमतां। चिन्तामणिं धीमतां। नित्यानन्दसुधां। नित्यानन्दसुधां। निरन्तररमा सौभाग्यमातन्वते। निरन्तररमा सौभाग्यमातन्वते। प्राक्पुण्याचल। प्राक्पुण्याचल। मार्गदर्शितसुधामूर्तिः। मार्गदर्शितसुधामूर्तिः। प्रसन्नः शिवः। प्रसन्नः शिवः। सोमः सद्गणसेवितो मृगधरः। सोमः सद्गणसेवितो मृगधरः। पूर्णस्तमो मोचकः। पूर्णस्तमो मोचकः। चेतः पुष्करलक्षितो भवति चेत्। चेतः पुष्करलक्षितो भवति चेत्। आनन्दपाथो निधिः। आनन्दपाथो निधिः। प्रागल्भ्येन विजृम्भते। प्रागल्भ्येन विजृम्भते। सुमनसां। सुमनसाम्। वृत्तिस्तदा जायते। वृत्तिस्तदा जायते। धर्मो मे चतुरङ्घ्रिकः सुचरितः। धर्मो मे चतुरङ्घ्रिकः सुचरितः। पापं विनाशं गतः। पापं विनाशं गतः। कामक्रोधमदादयो। कामक्रोधमदादयो। विगलिताः। विगलिताः। कालासुखाविष्कृताः। कालासुखाविष्कृताः। ज्ञानानन्त्यमहौषधिः सुफलिता। ज्ञानानन्दमहौषधि सुफलिता। कैवल्यनाथे सदा। कैवल्यनाथे सदा। मान्ये मानसपुण्डरीकनगरे। मान्ये मानसपुण्डरीकनगरे। राजावतंसे स्थिते। राजावतंसे स्थिते। धीयन्त्रेण। धीयन्त्रेण। वचोघटेन। वचोघटेन। कविताकुल्योपकुल्याक्रमैः। कविताकुल्योपकुल्याक्रमैः। आनीतैश्च सदाशिवस्य। आनीतैश्च सदाशिवस्य। चरिताम्भोरासि दिव्यामृतैः। चरिताम्भोरासि दिव्यामृतैः। हृत्केदारयुताश्च। हृत्केदारयुताश्च। भक्तिकलमाः। भक्तिकलमाः। साफल्यमातन्वते। साफल्यमातन्वते। दुर्भिक्षान्मम सेवकस्य। दुर्भिक्षान्मम के सेवकस्य। भगवन् विश्वेशभीतिः कुतः। भगवन् विश्वेशभीतिः कुतः। पापोत्पातविमोचनाय। पापोत्पातविमोचनाय। रुचिरैश्वर्याय मृत्युञ्जय। रुचिरैश्वर्याय मृत्युञ्जय। स्तोत्रध्याननतिप्रदक्षिण। स्तोत्रध्याननतिप्रदक्षिण। सपर्यालोकनाकर्णने। सपर्यालोकनाकर्णने। जिह्वा चित्तशिरोङ्घ्रि। जिह्वा चित्तशिरोङ्घ्रि। हस्तनयनश्रोत्रैरहं प्रार्थितो। हस्तनयनश्रोत्रैरहं प्रार्थितो। मामाज्ञापय। मामाज्ञापय। तन्निरूपय। तन्निरूपय। मुहुर्मामेव मामेव च। मुहुर्मामेव मामेव च। गाम्भीर्यं परिखापदं। गाम्भीर्यं परिखापदं। घनधृतिः प्राकार उद्यद्गुणः। घनधृतिः प्राकारवुद्यद्गुणः। स्तोमश्चाप्तबलं। स्तोमश्चाप्तबलं। घनेन्द्रियचयो। गणेन्द्रियचयो। द्वाराणि देहे स्थितः। द्वाराणि देहे स्थितः। विद्यावस्तु समृद्धिः। विद्यावस्तु समृद्धिः। इत्यखिल सामग्री समेते सदा। इत्यखिल सामग्री समेते सदा। दुर्गातिप्रियदेव। दुर्गातिप्रियदेव। मामकमनो दुर्गे निवासं कुरु। मामकमनो दुर्गे निवासं कुरु। मा गच्छस्त्वमितस्ततो गिरिश। मा गच्छत्वमितस्ततो गिरिश। भो मय्येव वासं कुरु। भो मय्येव वासं कुरु। स्वामिन्नादिकिरात। स्वामिन्नादिकिरात। मामकमनः। मामकमनः। कान्तारसीमान्तरे। कान्तारसीमान्तरे। वर्तन्ते बहुशो मृगा। वर्तन्ते बहुशो मृगा। मदजुषो। मदजुषो। मात्सर्यमोहादयः। मात्सर्यमोहादयः। तान् हत्वा। तान् हत्वा। मृगया विनोदरुचिता। मृगया विनोदरुचिता। लाभं च सम्प्राप्स्यसि। लाभं च सम्प्राप्स्यसि। करलग्नमृगः। करलग्नमृगः। करीन्द्रभङ्गो। करीन्द्रभङ्गो। घनशार्दूलविखण्डनोऽस्तजन्तुः। घनसार्धूलविखण्डनोऽस्तजन्तुः। गिरिशो विशदाकृतिश्च चेतः। गिरिशो विशदाकृतिश्च चेतः। कुहरे पञ्चमुखोऽस्ति मे कुतो भीः। कुहरे पञ्चमुखोऽस्ति मे कुतो भीः। छन्दःशाखिशिखान्वितैः। छन्दस्साक्षिशिखान्वितैः। द्विजवरैः संसेविते शाश्वते। द्विजवरैः संसेविते शाश्वते। सौख्यापादिनि खेदभेदिनि। सौख्यापादिनि खेदभेदिनि। सुधासारैः फलैर्दीपिते। सुधासारैः फलैर्दीपिते। चेतः पक्षिशिखामणे। चेतः पक्षिशिखामणे। त्यज वृथा सञ्चारमन्यैरलम्। त्यज वृथा सञ्चारमन्यैरलम्। नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु। नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु। आकीर्णे नखराजिकान्तिविभवैः। आकीर्णे नखराजिकान्तिविभवैः। उद्यत्सुधा वैभवैः। उद्यत्सुधा वैभवैः। आधौ ते च आधौ तेऽपि च। आदौ तेऽपि च। पद्मरागललिते। पद्मरागगलिते। हंसौरजैराश्रिते। हंसौरजैराश्रिते। नित्यं भक्तिवधूगणैश्च रहसि। नित्यं भक्तिवधुगणैश्च रहसि। स्वेच्छाविहारं कुरु। स्वेच्छाविहारं कुरु। स्थित्वा मानसराजहंस। स्थित्वा मानसराजहंस। गिरिजानाथाङ्घ्रिसौधान्तरे। गिरिजानाथाङ्घ्रिसौधान्तरे। शम्भुद्यानवसन्तसङ्गिनि। शम्भुद्यानवसन्तसङ्गिनि। हृदारामेघजीर्णच्छदाः। हृदारामेघजीर्णच्छदाः। स्रस्ता भक्तिलताश्चटा विलसिताः। स्रस्ता भक्तिलताच्छटा विलसिताः। पुण्यप्रवालश्रिताः। पुण्यप्रवालश्रिताः। दीप्यन्ते गुणकोरका। दीप्यन्ते गुणकोरका। जपवचः पुष्पाश्च सद्वासनाः। जपवचः पुष्पाणि सद्वासना। ज्ञानानन्दसुधामरन्दलहरी। ज्ञानानन्दसुधामरन्दलहरी। संवित्फलाभ्युन्नतिः। संवित्फलाभ्युन्नतिः। नित्यानन्दरसालयम्। नित्यानन्दरसालयम्। सुरमुनिस्वान्ताम्बुजाताश्रयम्। सुरमुनिस्वान्ताम्बुजाताश्रयम्। स्वच्छं। स्वच्छं। सद्विजसेवितं। स्वद्विजसेवितं। कलुषहृत्सद्वासनाविष्कृतं। कलुषहृत्सद्वासनाविष्कृतं। शम्भुध्यानसरोवरं। शम्भुध्यानसरोवरं। व्रजमनोहंसावतं सस्थिरं। व्रजमनोहंसावतंस्तस्थिरम्। किं क्षुद्राश्रयपल्वलभ्रमण। किं क्षुद्राश्रयपल्वलभ्रमण। सञ्जातश्रमं प्राप्स्यसि। सञ्जातश्रमं प्राप्स्यसि। आनन्दामृतपूरिता। आनन्दामृतपूरिता। हरपदाम्भोजालवालोद्यता। हरपदाम्भोजालावालोद्यता। स्थैर्योपघ्नमुपेत्य भक्तिलतिका। धैर्योपाग्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् उच्चैर्मानसकायमानपटली आक्रम्य निष्कल्मषा आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता भवतु मे सत्कर्म संवर्धिता। सन्ध्यारम्भ विजृम्भितम् सन्ध्यारम्भ विजृम्भितम् श्रुतिशिरस्थानान्तराधिष्ठितम् श्रुतिशिरस्थानान्तराधिष्ठितम् सप्रेम भ्रमराभिराममन सप्रेम भ्रमराभिरामम् सप्रेम भ्रमराभिरामम् असकृद्वासनाशोभितम् असकृत्सद्वासनाशोभितम् भोगीन्द्राभरणम् भोगीन्द्राभरणम् समस्तसुमनः पूज्यं गुणाविष्कृतम् समस्तसुमनः पूज्यां गुणाविष्कृतम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितम् शिवालिङ्गितम् भृङ्गीच्छा नटनोत्कटः भृङ्गीच्छा नटनोत्कटः मदग्राही स्फुरन्माधवाह्लादो करमदग्राही स्फुरन् माधवाह्लादो नादयुतो महासितवपुः नादयितो महासितवपुः पञ्चेषु नाचादृतः पञ्चेषु नाचादृतः सत्पक्षः सुमनो वनेषु सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनोराजीवे साक्षान्मदीये मनोराजीवे भ्रमराधिपो विहरताम् भ्रमराधिपो विहरताम् श्रीशैलवासी विभुः श्रीशैलवासी विभुः कारुण्यामृतवर्षिणम् कारुण्यामृतवर्षिणम् घनविपद्ग्रीष्मच्छिदा कर्मठम् घनविपद्ग्रीष्मच्छिदा कर्मठम् विद्यासस्य फलोदयाय विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिम् सुमनः संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्रिनिलयम् नृत्यद्भक्तमयूरमद्रिनिलयम् चञ्चज्जटामण्डलम् चञ्चज्जटामण्डलम् शम्भो वाञ्छति शम्भो वाञ्छति नीलकन्धर नीलकन्धर सदा त्वामे मनश्चातकः सदा त्वां मे मनश्चातकः आकाशेन शिखी आकाशेन शिखी समस्तफणिनां समस्तफणिनां नेत्राकलापीनता नेत्राकलापीनता नुग्राही प्रणवोपदेशनिनदैः नुग्राहि प्रणवोपदेशनिनदैः केकीति योगीयते केकीति योगीयते श्यामां शैलसमुद्भवां श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा घनरुचिं दृष्ट्वा नटन्तं मुदा नटन्तं मुदा वेदान्तोपवने विहाररसिकं वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे तं नीलकण्ठं भजे। सन्ध्याघर्मदिनात्ययो सन्ध्याघर्मदिनात्ययो हरिकराघाता प्रभूतानकध्वानो हरिकराघातप्रभूतानकध्वानो वारिदगर्जितं दिविषदां वारिदगर्जितं दिविषदां दृष्टिच्छटा चञ्चला। दृष्टिच्छटा चञ्चला। भक्तानां परितोषबाष्पविततिः। भक्तानां परितोषबाष्पविततिः। वृष्टिर्मयूरी शिवा। वृष्टिर्मयूरी शिवा। यस्मिन्नुज्ज्वलताण्डवं विजयते। यस्मिन्नुज्ज्वलताण्डवं विजयते। तं नीलकण्ठं भजे। तं नीलकण्ठं भजे। आध्यायामित तेजसे। आध्यायामित तेजसे। श्रुतिपदैर्वेद्याय स्वाध्यायते। श्रुतिपदैर्वेद्याय साध्यायते। विद्यानन्दमयात्मने। विद्यानन्दमयात्मने। त्रिजगतः संरक्षणोद्योगिने। त्रिजगतः संरक्षणोद्योगिने। ध्येयायाखिलयोगिभिः सुरगणैः। ध्येयायाखिलयोगिभिः सुरगणैः। ज्ञेयाय मायाविने। गेयाय मायाविने। सम्यक् ताण्डव सम्भ्रमाय जटिने। सम्यक् ताण्डव सम्भ्रमाय जटिने। सेयं नतिः शम्भवे। सेयं नतिः सम्भवे। नित्याय त्रिगुणात्मने। नित्याय त्रिगुणात्मने। पुरजिते कात्यायनी श्रेयसे। पुरजिते कात्यायनी श्रेयसे। सत्यायादिकुटुम्बिने। सत्यायादिकुटुम्बिने। मुनिमनः प्रत्यक्षचिन्मूर्तये। मुनिमनः प्रत्यक्षचिन्मूर्तये। मायासृष्टजगत्त्रयाय। मायासृष्टजगत्त्रयाय। सकलाम्नायान्तसञ्चारिणे। सकलाम्नायान्तसञ्चारिणे। सायं ताण्डवसम्भ्रमाय जटिने। सायं ताण्डवसम्भ्रमाय जटिने। सेयं नतिः शम्भवे। सेयं नतिः शम्भवे। नित्यं सोदरपूरणाय। नित्यं स्वोदरपोषणाय। सकलानुद्दिश्य वित्ताशया। सकलानुद्दिश्य वित्ताशया। व्यर्थं पर्यटनं करोमि। व्यर्थं पर्यटनं करोमि। भवतः सेवां न जाने विभो। भवतः सेवां न जाने विभो। मज्जन्मान्तरपुण्यपाकबलस्तस्त्वं। मज्जन्मान्तरपुण्यपाकबलस्त्वं। सर्वसर्वान्तरस्तिष्ठस्येव। सर्वसर्वान्तरस्तिष्ठस्येव। हितेन वा पशुपते। हितेन वा पशुपते। ते रक्षणीयोऽस्म्यहम्। ते रक्षणीयोऽस्म्यहम्। एको वारिजबान्धवः। एको वारिज बान्धवः। क्षितिनभो व्याप्तं तमोमण्डलं भित्त्वा। क्षितिनभो व्याप्तं तमोमण्डलं भित्त्वा। लोचनगोचरोऽपि भवति। लोचनगोचरोऽपि भवति। त्वं कोटिसूर्यप्रभः। त्वं कोटिसूर्यप्रभः। वेद्यः किं न भवस्यहो। वेद्यः किं न भवस्यहो। घनतरं कीदृग्भवेन्मत्तमः। घनतरं कीदृग् भवेत् भवेन्मत्तमः। तत्सर्वं व्यपनीय मे पशुपते। तत्सर्वं व्यपनीय मे पशुपते। साक्षात् प्रसन्नो भव। साक्षात् प्रसन्नो भव। हंसः पद्मवनं समिच्छति। हंस पद्मवनं समिच्छति। यथा नीलाम्बुदं चातकः। यथा नीलाम्बुदं चातकः। कोकः कोकनदप्रियं। कोकः कोकनदप्रियं। प्रतिदिनं चन्द्रं चकोरस्तदा। प्रतिदिनं चन्द्रं चकोरस्तथा। चेतो वाञ्छति मामकं पशुपते। चेतो वाञ्छति मामकं पशुपते। चिन्मार्गमृग्यं विभो। चिन्मार्गमृग्यं विभो। गौरीनाथ। गौरीनाथ। भवत्पादपद्मसेवया। भवत्पदाब्जयुगलं भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। कैवल्यसौख्यप्रदम्। रोधस्थोयहृतश्रमेण रोधस्तोयहृतश्रमेण पथिकश्चायं पथिकश्छायां पथिकश्चायान्तरो वृष्टितो पथिकश्छायां तरोर्वृष्टितो भीतः स्वस्थगृहं भीतः स्वस्थगृहं गृहस्थमतिथिः गृहस्थमतिथिः दीनः प्रभुं धार्मिकं दीनः प्रभुं धार्मिकम् దీపం సంతమసాకులశ్చ శిఖినం దీపం సంతమసాకులశ్చ శిఖినం సీతావృతస్త్వం తథా సీతావృతస్త్వం తథా చేతः సర్వభయాపహం చేతः సర్వభయాపహం వ్రజసుఖం వ్రజసుఖం శంభోః పదాంభోరుహం శంభో పదాంభోరుహం అంకోలం అంకోలం నిజబీజ సంతతిః నిజబీజ సంతతిః అయస్కాంతోపలం సూచికా అయస్కాంతోపలం సూచికా సాధ్వీ నైజ విభుం సాధ్వీ నైజ విభుం లతాక్షితిరుహం లతాక్షితిరుహం సింధుः సరిద్వల్లభం సింధుः సరిద్వల్లభం ప్రాప్నోతీహ ప్రాప్నోతీహ యథా తథా పశుపతేః యథా తథా పశుపతేః పాదారవిందద్వయం పాదారవిందద్వయం చేతో వృత్తిరుపేత్య తిష్టతి సదా చేతో వృత్తిరుపేత్య తిష్టతి సదా సా భక్తిరిత్యుచ్యతే. సా భక్తిరిత్యుచ్యతే. ఆనందాశ్రుభిరాతనోతి పులకం ఆనందాశ్రుభిరాతనోతి పులకం నైర్మల్యతశ్చాదనం నైర్మల్యతశ్ఛాదనం వాచా శంఖముఖస్థితైశ్చ వాచా శంఖముఖే స్థితైశ్చ జఠరాపూర్తిం చరిత్రామృతైః జఠరాపూర్తిం చరిత్రామృతైః రుద్రాక్షైర్భషితేన దేవ వపుషో రుద్రాక్షైర్భషితేన దేవ వపుషో రక్షాం భవద్భావనా రక్షాం భవద్భావనా పర్యంకే వినివేశ్య భక్తి జననీ పర్యంకే వినివేశ్య భక్తి జననీ భక్తార్భకం రక్షతి. భక్తార్భకం రక్షతి. మార్గావర్తిత పాదుకా పశుపతే మార్గావర్తిత పాదుకా పశుపతే రంగస్య కూర్చాయతే రంగస్య కూర్చాయతే గండూషాంబునిషేచనం గండూషాంబునిషేచనం పురరిపోర్దివ్యాభిషేకాయతే పురరిపోర్దివ్యాభిషేకాయతే కించిద్భక్షితమాంసశేషకబలం కించిద్భక్షితమాంసశేషకబలం నవ్యోపహారాయతే నవ్యోపహారాయతే. భక్తిః కిం న కరోత్యహో భక్తి కిం న కరోత్యహో వనచరో భక్తావతంసాయతే వనచరో భక్తావతంసాయతే. వక్షస్థాడనమంతకస్య వక్షస్థాడనమంతకస్య కఠినాపస్మార సమ్మర్దనం కఠినాపస్మార సంవర్ధనం భూభృత్పర్యటనం బుభృత్పర్యటనం నమత్సురశిరః కోటీర సంఘర్షణం నమత్సురశిరః కోటీర సంఘర్షణం కర్మేదం మృదులస్య తావక పదద్వంద్వస్య కర్మేదం మృదులస్య తావక పదద్వంద్వస్య కిం వోచితం కిం వోచితం మచ్చేతో మణిపాదుకా విహరణం మచ్చేతో మణిపాదుకా విహరణం శంభో తవాంగీకురు. శంభో సదాంగీకురు. वक्षस्ताडनशङ्कया। वक्षस्ताडनशङ्कया। विचलितो वैवस्वतो निर्जराः। विचलितो वैवस्वतो निर्जराः। कोटीरोज्ज्वलरत्नदीपकलिका। कोटीरोज्ज्वलरत्नदीपकलिका। नीराजनं कुर्वते। नीराजनं कुर्वते। दृष्ट्वा मुक्तिवधूस्तनोति। दृष्ट्वा मुक्तिवधुस्तनोति। निभृता श्लेषं भवानीपते। निभृताश्लेषं भवानीपते। यच्चेतस्तव पादपद्मभजनं। यच्चेतस्तव पादपद्मभजनं। तस्येह किं दुर्लभम्। तस्येह किं दुर्लभम्। क्रीडार्थं सृजसि। क्रीडार्थं सृजसि। प्रपञ्चमखिलं। प्रपञ्चमखिलम्। क्रीडामृगास्ते जनाः। क्रीडामृगास्ते जनाः। यत्कर्माचरितं। यत्कर्माचरितं। मया च भवतः प्रीत्यै। मया च भवतः प्रीत्यै। भवत्येव तत्। भवत्येव तत्। शम्भो स्वस्य कुतूहलस्य करणं। शम्भो स्वस्य कुतूहलस्य करणं। मच्चेष्टितं निश्चितं। मच्चेष्टितं निश्चितम्। तस्मान्मामकरक्षणं पशुपते। तस्मान्मामकरक्षणं पशुपते। कर्तव्यमेव त्वया। कर्तव्यमेव त्वया। बहुविधपरितोषबाष्पपूर। बहुविधपरितोषबाष्पपूर। स्फुटपुलकाङ्कितचारुभोगभूमिं। स्फुटपुलकाङ्कितचारुभोगभूमिं। चिरपदफलकाङ्क्षि सेव्यमानां। चिरपदफलकाङ्क्षि सेव्यमानां। परमसदाशिवभावनां प्रपद्ये। परमसदाशिवभावनां प्रपद्ये। अमितमुदमृतं। अमितमुदमृतं। मुहुर्दुहन्तीं। मुहुर्दुहन्तीं। विमलभवत्पदगोष्ठमावसन्तीं। विमलभवत्पदकोष्ठमावसन्तीं। सदय पशुपते सुपुण्यपाकां। सदय पशुपते सुपुण्यपाकां। मम परिपालय भक्तिधेनुमेकां। मम परिपालय भक्तिधेनुमेकाम्। जडता पशुता कलङ्किता। जडता पशुता कलङ्किता। कुटिलचरत्वं च नास्ति मयि देव। कुटिलचरत्वं च नास्ति मयि देव। अस्ति यदि राजमौले। अस्ति यदि राजमौले। भवदाभरणस्य नास्मि किं पात्रम्। भवदाभरणस्य नास्मि किं पात्रम्। अहरहसि रहसि स्वतन्त्रबुद्ध्या। अरहसि रहसि स्वतन्त्रबुद्ध्या। परिवसितुं सुलभः प्रसन्नमूर्तिः। वरिवसितुं सुलभः प्रसन्नमूर्तिः। अगणितफलदायकः प्रभुर्मे। अगणितफलदायक प्रभुर्मे। जगदधिको हृदि राजशेखरोऽस्ति। जगदधिको हृदि राजशेखरोऽस्ति। आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः। आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः। शिवस्मरणबाणगणैरमोघैः। शिवस्मरणबाणगणैरमोघैः। निर्जित्य किल्बिष निर्जित्य रिपून् निर्जित्य किल्बिष रिपून्। निर्जित्य किल्बिष रिपून्। विजयी सुधीन्द्रः। विजयी सुधीन्द्रः। सानन्दमावहति सुस्थिरराजलक्ष्मीम्। सानन्दमावहति सुस्थिरराजलक्ष्मीम्। ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशम्। ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशम्। भित्त्वा महाबलिभिः ईश्वरनाममन्त्रैः। भित्त्वा महाबलिभिरीश्वर नाम मन्त्रैः। दिव्याश्रितं भुजगभूषणमुद्वहन्ति। दिव्याश्रितं भुजगभूषणमुद्वहन्ति। ये पादपद्ममिह ते। ये पादपद्ममिह ते। शिवते कृतार्थाः। शिवते कृतार्थाः। भूदारतामुदवहद्यदपेक्षया श्री। भूदारतामुदवहद्यपेक्षया श्री। भूदार एव किमतः सुमते लभस्व। भूदार एव किमतः सुमते लभस्व। केदारमाकलितमुक्तिमहौषधीनां। केदारमाकलितमुक्तिमहौषधीनां। पादारविन्दभजनं परमेश्वरस्य। पादारविन्दभजनं परमेश्वरस्य। आशापाशक्लेश। आशापाशक्लेश। दुर्वासनादि। दुर्वासनादि। भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः। भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः। आशाशाटीकस्य पादारविन्दम्। आशाशाटीकस्य पादारविन्दम्। चेतः पेटीं वासितां मे तनोतु। चेतः पेटीं वासितां मे तनोतु। कल्याणिनं सरसचित्रगतिं सवेगम्। कल्याणिनं सरसचित्रगतिं सवेगम्। सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यम्। सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यम्। चेतस्तुरङ्गमधिरुह्य चरस्मरारे। चेतस्तुरङ्गमधिरुह्य चरस्मरारे। नेतः समस्तजगतां वृषभाधिरूढा। नेतः समस्तजगतां वृषभाधिरूढा। भक्तिर्महेशपदपुष्करमावसन्ति। भक्तिर्महेशपदपुष्करमावसन्ति। कादम्बिनीव कुरुते परितोषवर्षम्। कादम्बिनीव कुरुते परितोषवर्षम्। सम्पूरितो भवति यस्य मनस्तटाकः। सम्पूरितो भवति यस्य मनस्तटाकः। तज्जन्म सस्यमखिलं सफलं च नान्यत्। तज्जन्म सस्यमखिलं सफलं च नान्यत्। बुद्धिस्थिरा भवितुमीश्वरपादपद्मसक्ता। बुद्धिस्थिरा भवितुमीश्वरपादपद्मसक्ता। वधूर्विरहिणीव सदा स्मरन्ती। वधूर्विरहिणीव सदा स्मरन्ती। सद्भावना स्मरण दर्शन कीर्तनादि। सद्भावना स्मरण दर्शन कीर्तनादि। सम्मोहितैव शिवमन्त्रजपेन विन्ते। सम्मोहितेव शिवमन्त्रजपेन विन्ते। सदुपचार विधिष्वनुबोधिताम्। सदुपचार विधिष्वनुबोधिताम्। सविनयां सुहृदं समुपाश्रिताम्। सविनयां सुहृदं समुपाश्रिताम्। मम समुद्धर बुद्धिमिमां प्रभो। मम समुद्धर बुद्धिमिमां प्रभो। वरगुणेन नवोढवधूमिव। वरगुणेन नवोढवधूमिव। नित्यं योगि मनः सरोजदल। नित्यं योगि मनः सरोजदल। सञ्चारक्षमस्त्वत्क्रमः। सञ्चारक्षमस्त्वत्क्रमः। शम्भो तेन कथं। शम्भो तेन कथं। कठोरयमराड्वक्षः कवाटक्षतिः। कठोरयमराड्वक्षः कवाटक्षतिः। वक्षः कवाटक्षतिः। अत्यन्तं। अत्यन्तं। मृदुलं। मृदुलं। त्वदङ्घ्रियुगलं। त्वदङ्घ्रियुगलं। हा मे मनश्चिन्तयति। हा मे मनश्चिन्तयति। एतल्लोचनगोचरं कुरु विभो। एतल्लोचनगोचरं कुरु विभो। हस्तेन संवाहये। हस्तेन संवाहये। एष्यत्येष जनिम्। एष्यत्येष जनिम्। मनोस्य कठिनम्। मनोस्य कठिनम्। तस्मिन्नटानीति। तस्मिन्नटानीति। मद्रक्षायै गिरिसीम्नि। मद्रक्षायै गिरिसीम्नि। कोमलपदन्यासः पुराभ्यासितः। कोमलपदन्यासः पुरभ्यासितः। नो चेत् दिव्यगृहान्तरेषु। नो चेत् दिव्यगृहान्तरेषु। सुमनस्तल्पेषु वेद्यादिषु। सुमनस्तल्पेषु वेद्यादिषु। प्रायत्सत्सु शिलातलेषु नटनम्। प्रायत्सत्सु शिलातलेषु नटनम्। शम्भो किमर्थं तव। शम्भो किमर्थं तव। कञ्चित् कालमुमामहेश। कञ्चित् कालमुमामहेश। भवतः पादारविन्दार्चनैः। भवतः पादारविन्दार्चनैः। कञ्चित् ध्यानसमाधिभिश्च नतिभिः। कञ्चित् ध्यानसमाधिभिश्च नतिभिः। कञ्चित् कथाकर्णनैः। कञ्चित् कथाकर्णनैः। कञ्चित् कञ्चिदवेक्षणैश्च नुतिभिः। कञ्चित् कञ्चदवेक्षणैश्च नुतिभिः। कञ्चित् दशामीदृशीम्। कञ्चित् दशामीदृशीम्। यः प्राप्नोति मुदा। यः प्राप्नोति मुदा। त्वदर्पितमना। त्वदर्पितमना। जीवन् स मुक्तः खलु। जीवन् समुक्तः खलु। बाणत्वं। बाणत्वं। वृषभत्वमर्धवपुषा। वृषभत्वमर्थवपुषा। भार्यात्वमार्यापते। भार्यात्वमार्यापते। घोणित्वं सखिता। घोणित्वं सखिता। मृदङ्गवहता चेत्यादिरूपं दधौ। मृदङ्गवहता चेत्यादिरूपं दधौ। त्वत्पादे नयनार्पणं च कृतवान्। त्वत्पादे नयनार्पणं च कृतवान्। त्वद्देहभागो हरिः। त्वद्देहभागो हरिः। पूज्यात् पूज्यतरः स एव हि। पूज्यात् पूज्यतरः स एव हि। न चेत् को वा तदन्योऽधिकः। न चेत् को वा तदन्योऽधिकः। जननमृतियुतानां। जननमृतियुतानां। सेवया देवतानां। सेवया देवतानां। न भवति सुखलेशः। न भवति सुकलेशः। संशयो नास्ति तत्र। संशयो नास्ति तत्र। अजनिममृतरूपम्। अजनिममृतरूपम्। साम्बमीशं भजन्ते। साम्बमीशं भजन्ते। य इह परमसौख्यम्। य इह परमसौख्यम्। ते हि धन्या लभन्ते। ते हि धन्या लभन्ते। शिव। शिव। तव परिचर्या सन्निधानाय। तव परिचर्या सन्निधानाय। गौर्या भव। गौर्या भव। मम गुणधुर्यां। मम गुणधुर्यां। बुद्धिकन्यां प्रदास्ये। बुद्धिकन्यां प्रदास्ये। सकलभुवनबन्धो। सकलभुवनबन्धो। सच्चिदानन्दसिन्धो। सच्चिदानन्दसिन्धो। सदय हृदय गेहे। सदय हृदय गेहे। सर्वदा संवसत्वं। सर्वदा संवसत्वम्। जलधिमथनदक्षो। जलधिमथनदक्षो। नैव पातालभेदी। नैव पातालभेदी। न च वनमृगयायां। न च वनमृगयायां। नैव लुब्धः प्रवीणः। नैव लुब्धः प्रवीणः। अशनकुसुमभूषा। अशनकुशमभूषा वस्त्रमुख्यां सपर्यां वस्त्रमुख्यां सपर्यां कथय कथमहं ते कथय कथमहं ते कल्पयानीन्दुमौले कल्पयानीन्दुमौळे। पूजाद्रव्यसमृद्धयो विरचिताः पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पूजां कथं कुर्महे। पक्षित्वं न च वा किटित्वमपि पक्षित्वं न च वा किटित्वमपि न प्राप्तं मया दुर्लभं न प्राप्तं मया दुर्लभम्। जाने मस्तकमङ्घ्रिपल्लवमुमा जाने जाने मस्तकमङ्घ्रिपल्लवममा जाने न तेऽहं विभो न तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा तत्त्वेन तद्रूपिणा। अशनं गरलं अशनं गरलं फणिकलापो फणिकलापो वसनं चर्म च वाहनं महोक्षः वसनं चर्म च वाहनं महोक्षः मम दास्यसि किम् मम दास्यसि किम् किमस्ति शम्भो किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि तव पादाम्बुजभक्तिमेव देहि। यदा कृताम्भोनिधिसेतुबन्धनः यदा कृताम्भोनिधिसेतुबन्धनः करस्थलाधः कृतपर्वताधिपः करस्थलाथः कृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भवः भवानि ते लङ्घितपद्मसम्भवः तदा शिवार्चास्तव भावनक्षमः तदा शिवार्चस्तव भावनक्षमः। नतिभिर्नुतिभिस्त्वमीश नतिभिर्नुतिभिस्त्वमीश पूजा पूजाविधिभिर्ध्यानसमाधिभिः पूजाविधिभिर्ध्यानसमाधिभिः न तुष्टः न तुष्टः धनुषा मुसलेन धनुषा मुसलेन चास्मभिर्वा वदते चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि प्रीतिकरं तथा करोमि। वचसा चरितं वदामि वचसा चरितं वदामि शम्भोरहमुद्योगविधासु ते प्रसक्तः शम्भोरहमुद्योगविधासु ते प्रसक्तः। मनसा कृतिमीश्वरस्य सेवे मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदाशिवं नमामि। शिरसा चैव सदाशिवं नमामि। आद्या विद्या आद्या विद्या हृद्गता निर्गतासीत् हृद्गता निर्गतासीत्। विद्या हृद्या विद्या हृद्या हृद्गता त्वत्प्रसादात् हृद्गता त्वत्प्रसादात्। सेवे नित्यं श्रीकरं सेवे नित्यं श्रीकरं त्वत्पदाब्जां त्वत्पदाब्जां भावे मुक्तेर्भाजनं राजमौले भावे मुक्तेर्भाजनं राजमौळे। दूरीकृतानि दुरितानि दूरीकृतानि दुरितानि दुरक्षराणि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि। सारं त्वदीयचरितं सारं त्वदीयचरितं नितरां पिबन्तं नितरां पिबन्तं गौरीश मामिह समुद्धर सत्कटाक्षैः गौरीश मामिह समुद्धर सत्कटाक्षैः। सोमकलाधरमौलौ। सोमकलाधरमौलौ। कोमलघनकन्धरे महामहसि। कोमलघनकन्धरे महामहसि। स्वामिनि गिरिजानाथे। स्वामिनि गिरिजानाथे। मामकहृदयं निरन्तरं रमताम्। मामकहृदयं निरन्तरं रमताम्। सारसना। सारसना। ते नयने। ते नयने। तावेव करौ। तावेव करौ। स एव कृतकृत्यः। स एव कृतकृत्यः। या ये यौ यो भर्गम्। या ये यौ यो भर्गम्। वदति क्षेते सदार्चतः स्मरति। वदति क्षेते सदाचत् स्मरति। अतिमृदुलौ। अतिमृदुलौ। मम चरणौ। मम चरणौ। अतिकठिनं ते मनो भवानीश। अतिकठिनं ते मनो भवानीशाम्। इति विचिकित्सां सन्त्यज। इति विचिकित्सां सन्त्यज। शिव कथमासीत् गिरौ। शिव कथमासीत् गिरौ। तथा वेशः। तथा वेशः। धैर्याङ्कुशेन निभृतम्। धैर्याङ्कुशेन निभृतम्। रभसादाकृष्य भक्तिशृङ्खलया। रभसादाकृष्य भक्तिशृङ्खलया। पुरहरचरणालाने। पुरहरचरणालाणे। हृदयमदेभं बधा न चिद्यन्त्रैः। हृदयमदेभं बधा न चिद्यन्त्रैः। प्रचरत्यभितः। प्रचरत्यभितः। प्रगल्भवृत्त्या। प्रगल्भवृत्त्या। मदवानेश मनः करीगरीयान्। मदवानेश मनः करीगरीयान्। परिगृह्य नयनेन। परिगृह्य नयेन। भक्तिरज्वा। भक्तिरज्वा। परमस्थाणुपदम्। परमस्थाणुपदम्। दृढं नयामुम्। दृढं नयामुम्। सर्वालङ्कारयुक्तां। सर्वालङ्कारयुक्तां। सरलपदयुतां। सरलपदयुतां। साधुवृत्तां सुवर्णां। साधुवृत्तां सुवर्णां। सद्भिः संस्तूयमानां। सद्भिः संस्तूयमानां। सरसगुणयुतां। सरसगुणयुतां। लक्षितां लक्षणाढ्यां। लक्षितां लक्षणाढ्याम्। उद्यद्घोषाविशेषाम्। उद्यद्भूषाविशेषाम्। उपगतविनयाम्। उपगतविनयाम्। द्योतमानार्थरेखाम्। द्योतमानार्थरेखाम्। कल्याणीं देव। कल्याणीं देव। गौरीप्रिया। गौरीप्रिया। मम कविता कन्यकाम्। मम कविता कन्यकाम्। त्वं गृहाणा। त्वं गृहाण। इदं ते युक्तं वा। इदं ते युक्तं वा। परमशिवकारुण्यजलधे। परमशिवकारुण्यजलधे। गतौ तिर्यग्रूपं। गतौ तिर्यग्रूपं। तव पदशिरोदर्शनधिया। तव पदशिरोदर्शनधिया। हरिब्रह्माणौ। हरिब्रह्माणौ। तौ भुवि दिवि चरन्तौ श्रमयुतौ। तौ भुवि दिवि चरन्तौ श्रमयुतौ। कथं शम्भो स्वामिन्। कथं शम्भो स्वामिन्। कथय मम वेद्योऽसि पुरतः। कथय मम वेद्योऽसि पुरतः। स्तोत्रेणालम्। स्तोत्रेणालम्। अहं प्रवच्मि। अहं प्रवच्मि। न मृषा देवा विरिञ्चादयः। न मृषा देवा विरिञ्चादयः। स्तुत्यानां गणना प्रसङ्गसमये। स्तुत्यानां गणना प्रसङ्गसमये। त्वामग्रगण्यं विदुः। त्वामग्रगण्यं विदुः। माहात्म्याग्रविचारणप्रकरणे। माहात्म्याग्रविचारणप्रकरणे। धानातुषस्तोमवस। धानातुषस्तोमवस्त। धूतास्त्वां विदुरुत्तमोत्तमफलम्। धूतास्त्वां विदुरोत्तमोत्तमफलम्। शम्भो भवत्सेवकाः। शम्भो भवत्सेवकाः। ॐ। ॐ। कलाभ्यां। कलाभ्यां। चूडालङ्कृतशशिकलाभ्यां। चूडालङ्कृतशशिकलाभ्यां। निजतपः फलाभ्यां। निजतपः फलाभ्यां। भक्तेषु प्रकटितफलाभ्यां। भक्तेषु प्रकटितफलाभ्यां। भवतु मे शिवाभ्याम्। भवतु मे शिवाभ्याम्। अस्तोकत्रिभुवनशिवाभ्याम्। अस्तोकत्रिभुवनशिवाभ्याम्। हृदि पुनर्भवाभ्याम्। हृदि पुनर्भवाभ्याम्। आनन्दस्फुरदनुभवाभ्यां न तिर्यम्। आनन्दस्फुरदनुभवाभ्यां न तिर्यम्। ॐ। ॐ। नागेन्द्रहाराय त्रिलोचनाय। नागेन्द्र हाराति। नागेन्द्रहाराय। नागेन्द्रहाराय। त्रिलोचनाय। त्रिलोचनाय। भस्माङ्गरागाय महेश्वराय। सत्त्वाङ्ग। भस्माङ्गरागाय। भस्माङ्गरागाय। महेश्वराय। महेश्वराय। नित्याय शुद्धाय। नित्याय शुद्धाय। दिगम्बराय। दिगम्बराय। तस्मै नकाराय। तस्मै नसाराय। तस्मै नकाराय। तस्मै नकाराय। नमः शिवाय। नमः शिवाय। मन्दाकिनी। मन्दाकिनी। सलिल। कलिल। सलिल। सलिल। चन्दनचर्चिताय। चन्दनचर्चिताय। नन्दीश्वर। नन्दीश्वर। प्रमथनाथ। प्रमथनाथ। महेश्वराय। महेश्वराय। मन्दारमुख्य। मन्दारमुख्य। बहुपुष्पसुपूजिताय। बहुपुष्प। सुपूजिताय। सुपूजिताय। तस्मै मकाराय। तस्मै मकाराय। नमः शिवाय। नमः शिवाय। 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 गौरीवदनारविन्द। गौरीवधनाय। गौरीवदनारविन्द। गौरीवधनारविन्द। सूर्याय। सूर्याय। दक्षाध्वर। दक्षाध्वर। नाशनाय। नाशनाय। श्रीनीलकण्ठाय। श्रीनीलकण्ठाय। वृषध्वजाय। वृषदत्वराय। वृषध्वजाय। वृषवध्वजाय। वृषध्वजाय। वृषध्वजाय। तस्मै शिकाराय। तस्मै शिखाराय। नमः शिवाय। नमः शिवाय। वसिष्ठ। वसिष्ठ। कुम्भोद्भव। कुम्भोद्भव। गौतमादि। गौतमादि। मुनीन्द्र। मुनीन्द्र। देवार्चित। सेवार्चित। देवार्चित। सेवार्चित। देवार्चित। सेवार्चित। देवार्चित। सॉरी देवार्चित। शेखराय। शेखराय। चन्द्रार्क। चन्द्रार्क। वैश्वानरलोचनाय। वैश्वानरलोचनाय। तस्मै वकाराय। तस्मै वकाराय। नमः शिवाय। नमः शिवाय। यक्षस्वरूपाय। यश्वस्वरूपाय। जटाधराय। जटाधराय। पिनाकहस्ताय। पिनाकहस्ताय। सनातनाय। सनातनाय। दिव्याय। दिव्याय। देवाय। देवाय। दिगम्बराय। दिगम्बराय। तस्मै यकाराय। तस्मै यकाराय। नमः शिवाय। नमः शिवाय। ॐ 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 सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। ॐ शान्तिः शान्तिः शान्तिः।